शान्तिरन्तरिक्षं शान्तिरपृथ्वी शान्तिरावः शान्तिरोहदयः शान्तिः। श्री साकाराक्षर सेविताय नमः। ओम श्री विद्यासनोपविष्टाय नमः। ओम श्री अनंत मुक्ति पूजिताय नमः। ओम श्री सर्वकर्ण शक्ताय नमः। ओम श्री समर्थाय જ્યારે કરશો ત્યારે મહારાજ પાસે રહેવાય ને મહારાજ પણ બીજી જે વાત કહે તે પણ ત્યાં જાતિ ઊભી રાખે એ જ સિદ્ધાંત છે. હરિ ભજો સ્વામી નારાયણ સ્વામી નારાયણ સ્વામી નારાયણ નામ હરિ ભજો. हरि भजो स्वामी नारायण नाम रे हरि स्वामी नारायण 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 स्वामी स्वामी नारायण स्वामी नारायण स्वामी नारायण जनबंधनं मुनिवंदनं परिचर्चितोत्तम चंदनं प्रणमामि धर्मसुतां हरिं शुभकारी सद्गुणमालिनं जिततोषणं श्रिततोषणं कृतधर्मवंशविपोषणं क्षतरोषणं श्रुतजोषणं निजभक्तमानसपोषणं भुवनोद्भवादिविधारिणं भवहारि सद्गुणनायिनम् अन्नपायिनं सुखदायिनं नितकारि सज्जनयायिनं जनपावनं स्वजनावनं शुभधर्मभक्तिविभावनं प्रणमामि धर्मसुतां हरिं शुभकारी सद्गुणमालिनं तनोतनं मुनिबोधनं दलितं क्षमाखिलतोदनं प्रणमामि धर्मसुतां हरिं शुभकारी सद्गुणमालिनम्. હિંડોર નામે